श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 90तमः सर्गः। युध्यमानौ तु तौ दृष्ट्वा प्रसक्तौ नरराक्षसौ प्रभिन्नाविव मातङ्गौ परस्परवधैषिणौ। तौ द्रष्टुकामः सङ्ग्रामे परस्परगतौ बली शूरः स रावणभ्राता तस्थौ सङ्ग्राममूर्धनि। ततो विस्फारयामास महद्धनुरवस्थितः उत्ससर्ज च तीक्ष्णाग्रान् राक्षसेषु महाशरान्। ते शराः शिखिसङ्काशाः निपतन्तः समाहिताः राक्षसान् दारयामासुः वज्राणीव महागिरीन्। विभीषणस्यानुचराः तेऽपि शूलासिपट्टिसैः चिच्छिदुः समरे वीरान् राक्षसान् राक्षसोत्तमाः। राक्षसैस्तैः परिवृतः स तदा तु विभीषणः बभौ मध्ये प्रहृष्टानां कलभानामिव द्विपः। ततः सञ्चोदयानो वै हरीन् रक्षोरणप्रियान् उवाच वचनं काले कालग्नो रक्षसां वरः। एकोऽयं राक्षसेन्द्रस्य परायणमिव स्थितः एतच्छेषं बलं तस्य किं तिष्ठत हरीश्वराः। अस्मिन् विनिहते पापे राक्षसे रणमूर्धनि रावणं वर्जयित्वा तु शेषमस्य बलं हतम्। प्रहस्तो निहतो वीरः निकुम्भश्च महाबलः कुम्भकर्णश्च कुम्भश्च धूम्राक्षश्च निशाचरः। जम्बुमाली महामाली तीक्ष्णवेगोशनिप्रभः सुप्तघ्नो यज्ञकोपश्च वज्रदंष्ट्रश्च राक्षसः। संह्रादी विकटो निघ्नः तपनो दमयेव च प्रघासः प्रघसश्चैव प्रजङ्घो जङ्घ एव च। अग्निकेतुश्च दुर्धर्षः रश्मिकेतुश्च वीर्यवान् विद्युज्जिह्वो द्विजिह्वश्च सूर्यशत्रुश्च राक्षसः। अकम्पनः सुपार्श्वश्च चक्रमाली च राक्षसः कम्पनः सत्त्ववन्तौ तौ देवान्तकनरान्तकौ। एतान्निहत्यातिबलान् बहून् राक्षससत्तमान् बाहुभ्यां सागरं तीर्त्वा लङ्घ्यतां गोष्पदं लघु। एतावदेव शेषं वः जेतव्यमिह वानराः हताः सर्वे समागम्य राक्षसा बलदर्पिताः। अयुक्तं निधनं कर्तुं पुत्रस्य जनितुर्मम घृणाम् अपास्य रामार्थे निहन्यां भ्रातुरात्मजम्। हन्तु कामस्य मे बाष्पं चक्षुश्चैव निरुध्यति
तमेवैष महाबाहुः लक्ष्मणः शमयिष्यति। वानराघ्नतसम्भूय भृत्यान् अस्य समीपगान् इति तेनातियशसा राक्षसेनाभिचोदिताः वानरेन्द्रा जहृषिरे लाङ्गूलानि च विव्यधुः। ततस्ते कपिशार्दूलाः क्ष्वेळन्तश्च मुहुर्मुहुः मुमुचुर्विविधान्नादान् मेघान् दृष्ट्वेव बर्हिणः। जाम्बवानपि तैः सर्वैः स्वयूथैरपि संवृतः अश्मभिस्ताडयामास नखैर्दन्तैश्च राक्षसान्। निघ्नन्तं वृक्षाधिपतिं राक्षसास्ते महाबलाः परिवव्रुर्भयं त्यक्त्वा तमनेकविधायुधाः। शरैः परशुभिः तीक्ष्णैः पट्टिसैर्यष्टितोमरैः जाम्बवन्तं रुधे जघ्नुः निघ्नन्तं राक्षसीं चमूम्। ससम्प्रहारस्तुमुलः संजग्ने कपिरक्षसां देवासुराणां क्रुद्धानां यथा भीमो महास्वनः। हनूमानपि संक्रुद्धः सालमुत्पाट्य वीर्यवान् स लक्ष्मणं स्वयं पृष्ठात् अवरोप्य महामनाः। रक्षसां कदनं चक्रे समासाद्य सहस्रशः। स दत्त्वा तुमुलं युद्धं पितृव्यस्येन्द्रजिद्युधि लक्ष्मणं परवीरघ्नं पुनरेवाभ्यधावत। तौ प्रयुद्धौ तदा वीरौ मृधे लक्ष्मणराक्षसौ शरौघान् अभिवर्षन्तौ जघ्नतुस्तौ परस्परम्। अभीक्ष्णमन्तर्दधतुः शरजालैर्महाबलौ चन्द्रादित्या विवोष्णान्ते यथा मेघैस्तरस्विनौ। न ह्यादानं न सन्धानं धनुषो वा परिग्रहः न विप्रमोक्षो बाणानां न विकर्षो न विग्रहः। न मुष्टिप्रतिसन्धानं न लक्ष्यप्रतिपादनम् अदृश्यत तयोस्तत्र युध्यतोः पाणिलाघवात्। चापवेगविनिर्मुक्तबाणजालैः समन्ततः अन्तरिक्षेऽभिसञ्छन्ने न रूपाणि चकासिरे। लक्ष्मणो रावणिं प्राप्य रावणिश्चापि लक्ष्मणम् अव्यवस्था ताभ्याम् अन्योन्यविग्रहे। ताभ्याम् उभाभ्यां तरसा विसृष्टैर्विशिखैः सितैः निरन्तरमिवाकाशं बभूव तमसावृतम्। तैः पतद्भिश्च बहुभिः तयोः शरशतैः सितैः दिशश्च प्रदिशश्चैव बभूवुः शरसङ्कुलाः। तमसा संवृतं सर्वम् आसीद्भीमतरं महत् अस्तङ्गते सहस्रांशौ संवृतं तमसेव हि। रुधिरौघमहानद्यः प्रावर्तन्त सहस्रशः
क्रव्यादादारुणा वाग्भिः चिक्षिपुर्भीमनिस्वनम् न तदानीं ववौ वायुः न च जज्वालपावकः स्वस्त्यस्तु लोकेभ्य इति जजल्पुश्च महर्षयः सम्पेतुश्चात्र सम्प्राप्ताः गन्धर्वाः सहचारणैः अथ राक्षससिंहस्य कृष्णान् कनकभूषणान् शरैश्चतुर्भिः सौमित्रिः विव्याध चतुरोहयान् ततोपरेण भल्लेन सितेन निसितेन च सम्पूर्णायुतमुक्तेन सुपत्रेण सुवर्चसा महेन्द्राशनिकल्पेन सूतस्य विचरिष्यतः सतेन बाणाशनिना तलशब्दानुनादिना लाघवाद्राघवः श्रीमान् शिरः कायादपाहरत् स यन्तरिमहातेजाः हते मण्डोदरीसुतः स्वयं सारथ्यमकरोत् पुनश्च धनुरस्पृशत् तदद्भुतमभूत्तत्र सामर्थ्यं पश्यतां युधि हयेषु व्यग्रहस्तं तं विव्याधनिशितैः शरैः धनुष्यथ पुनर्व्यग्रे हयेषु मुमुचे शरानु छिद्रेषु तेषु बाणेषु सौमित्रिः शीघ्रविक्रमः अर्दयामास बाणौघैः विचरन्तम् अभीतवत् निहतं सारथिं दृष्ट्वा समरे रावणात्मजः प्रजहौ समरोद्धर्षं विषण्णः स बभूवः विषण्णवदनं दृष्ट्वा राक्षसं हरियूथपाः ततः परमसंहृष्टाः लक्ष्मणं चाभ्यपूजयन् ततः प्रमाथी शरभः रभसो गन्धमादनः अमृष्यमाणाश्चत्वारः चक्रुर्वेगं हरीश्वराः ते चास्य हयमुख्येषु तूर्णम् उत्प्लुत्य वानराः चतुर्षु सुमहावीर्याः निपेतुर्भीमविक्रमाः तेषाम् अधिष्ठितानां तैः वानरैः पर्वतोपमैः मुखेभ्यो रुधिरं रक्तं हयानां समवर्तत ते हयामथिता भग्नाः व्यसवो धरणीं गताः ते निहत्य हयांस्तस्य प्रमध्य च महारथम् पुनरुत्पत्य वेगेन तस्थुः लक्ष्मणपार्श्वतः सहताश्वादवप्लुत्य रथान्मथितसारथेः शरवर्षेण सौमित्रिम् अभ्यधावत रावणिः ततो महेन्द्रप्रतिमः स लक्ष्मणः पदातिनं तं निशितैः शरोत्तमैः सृजन्तमाजौ निशितान् शरोत्तमान् भृशं तदा बाणगणैर्न्यवारयत् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 90तमः सर्गः।